Narayanyam, combining chapters 59 and 60 in this video. Chapter 59. Twadvapurnavakalaaya komalam premadोहनमशेषमोहनं ब्रह्मतत्त्वपरचिन्मुदात्मकं वीक्ष्य सम्मुमुहुरन्वहं स्त्रियः मन्मथोन्मथितमानसाक्रमात् त्वद्विलोकनरतास्ततस्ततः गोपिकास्तवनसेहिरे हरे काननोपगतिमप्यहर्मुखे निर्गते भवति दत्तदृष्टयस्त्वद्गतेन मनसा मृगेक्षणाः वेणुनादमुपकर्ण्य दूरतस्त्वद्विलासकथयाभिरे मिरे काननान्तमितवान् भवानपि स्निग्धपादपतले मनोरमे व्यत्ययाकलितपादमस्थितः प्रत्यपूरयत वेणुनालिकां मारबाणधुतकेचरीकुलं निर्विकारपशुपक्षिमण्डलं द्रावणं च दृशदामपि प्रभो तावकं व्यजनि वेणुकूजितम् वेणुरन्ध्रतरलाङ्गुलीदलं तालसञ्चलितपादपल्लवं तत्स्थितं तव परोक्षमप्यहो संविचिन्त्य मुमुहुर्व्रजाङ्गनाः निर्विशङ्कभवदङ्गदर्शिनीः खेचरी खगमृगान् पशूनपि त्वत्पदप्रणयिकाननं च ता धन्यधन्यमिति नन्वमानयन् आपिबेयमधरामृतं कदा वेणुमुक्तरसशेषमेकदा दूरतो बत कृतं दुराशयेति आकुला मुहुरिमा समामुहन् प्रत्यहं च पुनरित्थमङ्गनाश्चित्तयो निज नितादनुग्रहात् बद्धरागविवशास्त्वयि प्रभो नित्यमापुरिह कृत्यमूढताम् रागस्तावज्जायते हि स्वभावात् मोक्षोपायो यत्नत स्यान्न वा स्यात् तासां त्वेकं तद्वयं लब्धमासीत् भाग्यं भाग्यं पाहि मां मारुतेश नारायणाखिलगुरो भगवन्नमस्ते. Chapter 60. मदनातुरचेतसोन्वहं भवदङ्घ्रिद्वयदास्य काम्यया यमुनातटसीं निसैकतीं तरलाक्ष्यो गिरिजां समार्चिचन् तव नाम कथारता समं सुदृशप्रातरुपागता नदीम् उपहारशतैरपूजयन् दयितो नन्दसुतो भवेदिति इति मासमुपाहितव्रतास्तरलाक्षीरभिवीक्ष्य ता भवान् करुणामृदुलो नदीतटं समयासीत्तदनुग्रहेच्छया नियमावसितौ निजाम्बरं तटसीमन्यवमुच्यतास्तदा यमुना जलखेलनाकुलाः पुरतस्त्वामवलोक्य लज्जिताः त्रपयानमिताननास्वथो वनिता स्वम्बरजालमन्तिके निहितं परिगृह्य भूरुहो विटपं त्वं तरसाधिरूढवान् इह तावदुपेत्य नीयतां वसनं वसुदृशो यथायथम् इति नर्ममृदुस्मिते त्वयि ब्रुवति व्यामुमुहे वधूजनैः अयि जीवचिरं किशोरनस्तव दासीरवशीकरोषि किं प्रदिशाम्बरमम्बुजेक्षणेति उदितस्त्वं स्मितमेव दत्तवान् अधिरुह्य तटं कृताञ्जलिः परिशुद्धा स्वगति निरीक्ष्यताः वसनान्यखिलान्यनुग्रहं पुनरेवं गिरमप्यदामुदा
विदितं ननु वो मनीषितं वदितारस्त्विह योग्यमुत्तरं यमुनापुलिने सचन्द्रिकाः क्षणदा इत्यबलास्त्वम् ऊचिवान् उपकर्ण्य भवन्मुखच्युतं मधुनिष्यन्दिवचो मृगीदृशः प्रणयादयि वीक्ष्य वीक्ष्यते वदनाब्जं शनकैर्गृहं गताः इति नन्वनुगृह्य वल्लवीर्विपिनान्तेषु पुरेव सञ्चरन् करुणाशिशिरो हरे हरत् त्वरया मे सकलामयावलिं नारायणा अखिलगुरो भगवन्नमस्ते।